ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवं तोष्टुयमानोऽप्यगुणो विभृगिजयतेतरां पूर्वार्थे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र वैदिकीप्रक्रिया इत्याख्यं प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे द्वितीयस्य अध्यायस्य तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीये पाठे तत्र सर्वादौ अस्माभिः विगतपाठे आरब्धं यत् सूत्रं हेमन्तशिशिरावहोरात्रे तच्छन्दसि इति तस्य अर्थः उदाहरणानि च दृष्टानि। तत्रोक्तं द्वन्द्वः पूर्ववल्लिङ्गः इति। तत्र हेमन्तश्च शिशिरश्च अथवा हेमन्तश्च शिशिरञ्च हेमन्तशिशिरौ इति साधितम्। एवमेव अहश्च रात्रिश्च अहोरात्रे इति साधितम्। ततः अदिप्रभृतिभ्यः शपः इत्यत्र बहुलं छन्दसि सूत्रं पठितं। तत्र बहुलं शपः लुक् भवति इति तस्य अर्थः दृष्टः। वृत्रं हनति वृत्रः, तत्र हनति इति प्रयोगे शपः लुक् बहुलग्रहणसामर्थ्यात् क्वचित् अप्रवृत्तिः इति आश्रयणद्वारा न जाता। अहिः शयते, वस्तुतः शेते भवेत् परन्तु शयते इति उदाहरणं तत्र दृष्टम्। अत्र लुक् न इत्युक्तं। ततः अदादिभिन्नेपि क्वचित् लुक् भवति इति चोक्तम्। त्राध्वन्नो देवाः इति अत्र लुक् जातः। अदादिगणः नास्ति चेदपि लुक् शपः जातः। ततः तत्र जुहोत्यादिभ्यः श्लुः इति एतदनन्तरं यत् पठितं सूत्रं तत् पठितं। तत्र बहुलं छन्दसि इति सूत्रेण तदेव उक्तं, नाम क्वचित् लुक् न भवति, क्वचित् श्लुः न भवति, क्वचित् श्लुः भवति इति तत्र पठितम्। ततः अग्रे तस्य उदाहरणानि दृष्टानि। दातिप्रियाणि चिद्वसु, ततः अन्यत्रापि नाम जुहोत्यादिभिन्नगणेपि एषा व्यवस्था द्रष्टव्या। पूर्णा विवष्टी इति, तत्र विवष्टि इति श्लौ सति श्लौ इति इत्यनेन द्वित्वादिकं सर्वं विहितं। ततः अस्य अध्यायस्य वेदसम्बद्धम् अन्तिमं सूत्रं पठितं। मन्त्रे घसःवर्णशवृदहात् वचकृगमिजनिभ्यो लेः इति। तत्र एभ्यः लेर्लुक् स्यात् मन्त्रे इति सूत्रस्य अर्थः दृष्टः। अक्षन्नमीमदन्त हि इति उदाहरणं दृष्टं। तत्रोक्तं घस्लादेशस्य गमहन इत्युपधः लोपे शासिवसिगसीनाम् इति शः माह्वर्मित्रस्य इति अग्रिमम् उदाहरणं दृष्टं। धूर्तिः प्रणक् मर्त्यस्य, तत्र सन्धिकार्यद्वारा प्रणङ्मर्त्यस्य इति जातम्। न शेर्वा इति विकल्पेन कुत्वम् अपि तत्र ग्रन्थकारेण चर्चितं। ततः सुरुचो वेन आवः इति आवः अग्रिमम् उदाहरणं साधितं। ततः आधक् इति मान आधक् इति। ततः आत् इति आकारान्तग्रहणं भवति इत्युक्तम्। अतः आप्राद्या वा पृथिवी इति प्रा इति रूपं तत्र साधितं। शाकल्यलोपादिव्यवस्थापि तत्र दृष्टा लुङि। सर्वाणि इमानि लुङः एव रूपाणि उदाहरणानि दृष्टानि अस्माभिः। ततः परावर्भारभृद्यथा इति उदाहरणं साधितम्। अक्रन्नुषासः, अक्रन् इति रूपं साधितं। त्वयैरञ् जगृमांसो अनुग्मन् इति च उदाहरणं साधितं।
ततः उक्तं मन्त्रग्रहणं ब्राह्मणस्याप्युपलक्षणम् इति। अतः ब्राह्मणग्रन्थे प्रयुक्तः प्रयोगः अज्ञात इत्यपि सिद्ध्यति। अत्र लेः लुकि सति, नाम च्लेः लुकि सति इति भावः। अज्ञातवा अस्य दन्ताः इति पठितं। ततः तत्र उक्तं विभाषानुवृत्तेर्नेह इति। क्व न इति चेत् नता अगृह्णन् अजनिष्टहिषा हिषः इति अजनिष्ट इति तत्र चलेः अलुकि सति इदम् अपि रूपं भवति इति तत्र पठितं। ततः एतावान् विशेषः एव गते पाठे प्रवृत्तः। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। अनुग्मन्निति अनुपूर्वाच्छतेर्धिः अनुपूर्वात् गच्छतेर्थिः गमः इत्युपधालोपः ननु मन्त्रशब्दः संहितायां रूढ इति अज्ञतेत्यादौ ब्राह्मणप्रयोगे लुङ् न प्राप्नोतीत्याशङ्क्याः मन्त्रग्रहणमित्यादि अज्ञतेति गमः इत्युपधालोपः ब्राह्मणप्रयोगोऽयं मन्त्रेति किम् अघसत् अह्वार्षीत् अनशत् अवारीत् अधाक्षीत् अप्रासीः अवर्जीत् अकार्षीत् अगमत अजनि अजनिष्ट इति वैदिकीप्रकरणे द्वितीयोऽध्यायः इति एतावान् विशेषः अस्माकं क्रमे गते पाठे प्रवृत्तः अभूत्। अयं द्वितीयाध्यायस्य द्वितीयः पाठः अस्माकं क्रमे प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे वैदिकीप्रक्रिया इति प्रकरणस्य तृतीयः अध्यायः आरब्धः भवति। तृतीयस्यापि अध्यायस्य तदिदं सः अयं प्रथमः पाठः आरब्धः अस्माकं क्रमे भवति। तत्र सूत्रं पठनीयं वर्तते। सूत्रं भवति इत्थं प्रथमं व्याख्याता तत्र इङ्गितं करोति अभ्युत्सादयाम् इति। समग्रं सूत्रं वयं पश्यामश्चेत् अभ्युत्सादयां प्रजनयां चिकयां रमयामकः पावयां क्रियाद्विदामकृन्निच्छन्दसि। पुनः वदामि अभ्युत्सादयां प्रजनयां चिकयां रमयामकः पावयां क्रियाद्विदामकृन्निच्छन्दसि इति भवति इदं सूत्रम्। पदविभागम् आदौ पश्यामः। अभ्युत्सादयाम् इति प्रथमान्तं भवति। प्रजनयाम् इत्यपि प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनं। चिकयां रमयां चिकयाम् इत्यपि प्रथमान्तं, रमयाम् इत्यपि प्रथमान्तम्। अकः इति पदं तु तिङन्तं भवति। कथं भवति इति ज्ञास्यते। पावयां क्रियात् इत्यपि तिङन्तं भवति। विदामक्रन् इत्यपि तिङन्तं पदं भवति। इति अव्ययं भवति। छन्दसि इति सप्तमी विभक्तेः एकवचनान्तं भवति। छन्दस् इति एतस्य शब्दस्य प्रकृते विदां कुर्वन्त्वित्यन्यतरस्याम् इत्यस्मात् सूत्रात् अन्यतरस्याम् इत्यनुवर्तते। तद् व्याख्याता किं कथयति इति पश्यामः। अभ्युत्सादयाम् इत्यादयश्छन्दसि विषये अन्यतरस्यान् निपात्यन्ते इति। अभ्युत्सादयाम् इत्यादयः अत्र केचन शब्दाः पठिताः वर्तन्ते। ते छन्दसि विषये एवं रीत्या
निपात्यन्ते। छन्दः नाम वेदः, तदस्माभिः ज्ञायते। अग्रे कथयति षड्ल विशरणगत्यवसादनेषु, एवं खलु। जनीप्रादुर्भावे नाम अभ्युत्सादयाम् इत्यत्र षड्लु धातुः सः उक्तः। प्रजनयाम् इत्यत्र जनीप्रादुर्भावे इति, एवं खलु। चिकयाम् इत्येतस्य विषये उक्तवान् खलु, तत्र चिञ् चयने इति स्यात् वा पश्यामः। रमुक्रीडायां, प्रायः रमयाम् एतस्य कृते वदति। रमुक्रीडायां ण्यन्तेभ्यः एभ्यः नाम एते ये परिगणिताः एभ्यः ण्यन्तेभ्यः लुङि आम् प्रत्ययः निपात्यते इति, एवं खलु। एते शब्दाः सिद्धाः एव निपातिताः वर्तन्ते इति भावः। ततः अग्रे कथयति ज्ञचयने शुद्धात् अस्मात् आम् प्रत्यये द्विर्वचनं कुत्वञ्च इति। चिकयाम् इत्येतस्य कृते इदं कथयन्नस्ति। वस्तुतः क्रमानुरोधेन कथयति चेत् तर्हि जनीप्रादुर्भावे एतदनन्तरम् इदं वक्तव्यं चिञ्चयने इति इत्यस्ति। अस्तु, अग्रे किमुक्तवान्? शुद्धात् आम् प्रत्यये द्विर्वचने कुत्वञ्च। अस्तु, अक इति प्रत्येकं सम्बध्यते। अकः इत्येतस्य प्रत्येकं सम्बन्धः वर्तते। अकः इत्येतस्य अभ्युत्सादयामकः, प्रजनयामकः, चिकयामकः इत्यादीनि रूपाणि अग्रे साधनीयानि वर्तन्ते इति भावः। सर्वैः सह अस्य सम्बन्धः वर्तते इति भावः। तदाह आद्येष्विति इति उपरि सूत्रार्थः द्रष्टव्यः। किं कथयति? आद्येषु चतुर्षु लुङि आम् अकः इत्यनुप्रयोगश्च। केते? अभ्युत्सादयां, प्रजनयां, चिकयां, रमयाम् एते ये सन्ति। लुङि परतः आम् इति अनुप्रयुज्यते, अपि च आम् इति प्रत्ययः भवति, अक इत्येतस्य च अनुप्रयोगः भवति इति भावः। अक इत्येतस्यापि रूपसिद्धिं प्रदर्शयति कः ग्रन्थकारः, अतः तत् पश्यामः सकृत्। कथयति क्रियो लुङि तिपि च्लेः मन्त्रे घस इत्यादिना लुकु नाम क्रिय धातोः लुङ् भवति, तिप् भवति। का स्थितिः? कृ ति च्लि प्रत्ययः, कृ च्लि ति मन्त्रे घसवर्णशब्दधातुकृञ्जनिभ्यो लेः कत पाठे यत् सूत्रं पठितं तेन सूत्रेण च्लेः लुक् भवति। कृ अ, एवं खलु। ततः तिपः हल्ङ्यादिलोपः क्षन्तव्यः, कृत् इति जातं खलु। ततः गुणः भवेत् धातोः, एवं खलु। अडागमः च न स्मर्तव्यः। अकृ गुणः, ऋस्थाने अर् इति गुणः। अकर् रेफस्य विसर्गः अकः, सः अकः अयम् अत्र वर्तते इति भावः। अवगम्यते खलु? अस्तु, अग्रे पश्यामः। अभ्युत्सादयामक इति आम इति लुङो लुकु इति। अभ्युत्सादयामक इति आम इति लुङः लुक् नाम आमः एतेन लेर् लुक् लुङः लुक् भवति इति उच्यते। अस्तु, तर्हि किं रूपम्? अभ्युत्सादयाम् इति। अत्र क्रमशः सर्वापि रूपसिद्धिः द्रष्टव्या चेत् तदेव ण्यन्तः सदधातुः भवति, एवं खलु। अतः सादि इति जायते। अभि अपि च उत् एतत् उपसर्गद्वयमत्र वर्तते। अभि उत् यणसन्धिः भवति, अभ्युत् सादि इति भवति, एवं खलु। ततः प्रकृते आम् इति अत्र निपात्यते।
प्रत्ययः अभ्युत्सादि आम् अभ्युत्सादयां धातोः गुणः भवति एकारः अयादेशश्च भवति अभ्युत्सादे आम् अभ्युत्सादय आम् अभ्युत्सादयां लुङ्परकस्य कृधातोः अनुप्रयोगः भवति अभ्युत्सादयां कृत् तद् अक इति जायते अधुनैव अक् इत्यस्य रूपसिद्धिः कृता खलु अभ्युत्सादि अभ्युत्सादयाम् अक अभ्युत्सादयामक अकरत्त ति इति इतश्च इकारलोपः अकरत्त इत्यत्र रेफस्य च सस्य ऋत्विसर्गे भवति इत्युक्तमेव खलु अतः अभ्युत्सादयामकः इति सिद्धं भवति समीचीनं विकल्पेन इदं भवति नाम एतद् आम् अपि च अक इत्येतस्य अनुप्रयोगः इत्यादिकं सर्वम् एतत् कार्यं वैकल्पिकं विकल्पेन भवति अग्रे तत्र उच्यते अभ्युदसीषदत् इति मूले पश्यन्तु अभ्युदसीषदत् इति लोके एतत्तु लोके भवति इति भावः तदेव अभ्युत् सादि लुङ् एतावत्तु सर्वं पूर्वदेव भवति ततः अडागमः भवति चिलिः भवति चिलेः चङादेशः भवति ततः उपधा ह्रस्वः भवति णौचङ्ग्युपधाया ह्रस्वः चङि इत्यनेन द्वित्वम् अभ्यासकार्यं सर्वं भवति णेरणिटि इत्यनेन णेः लोपः अभ्युत् अससद् अत् ततः सन्वद्भावः सन्न्यतः इत्यनेन अभ्यासस्य इकारः दीर्घो लघोः इत्यनेन दीर्घः षत्वादिकं कृत्वा यणञ्च कृत्वा अभ्युदसीषदत् इति रूपं भवति तदेव व्याख्यातः सर्वं कथयन् अस्ति प्रक्रियां नाम अभ्युदसीषदत् इत्येतस्य सर्वां प्रक्रियां व्याख्यातः कथयन् अस्ति व्याख्यातः अपि कथयन् अस्ति सदेर्ण्यन्ताल् लुङि चङि णौ चङ्ग्युपधायाः इति ह्रस्वः चङि इति दुर्वचनं हलादिशेषः सन्मल्लघुनि इति सन्वद्भावे सन्न्यतः इति त्वं दीर्घो लघोः लोक इति मूले उक्तं खलु अभ्युदसीषददिति लोके लोक इति व्याख्यातः कृते वेदेऽपि पाक्षिकमिदं बोध्यं नाम वेदे सर्वात्मना इति न पाक्षिकम् अभ्युदसीषदत् इत्यपि दृश्यते अभ्युत्सादयामकः इत्यपि दृश्यते इति भावः तर्हि विशिष्टा एषा व्यवस्था प्रकृते लुङ् सम्बद्धा भवति तदनन्तरम् अग्रे किमुच्यते इति पश्यामः व्याख्यात्र मूले वा विदां कुर्वन्तु इति सूत्रात् अन्यतरस्यां ग्रहणानुवृत्तेः इति नाम पाक्षिकमिति एतत् अनुवृत्तिविचारः पूर्वमपि उक्तः आसीत् अधुनापि व्याख्यातुः पङ्क्तेः अनुसारं पठितः अस्तु ततः अग्रे किं वदति इति पश्यामः पावयामिति परन्तु ततः पूर्वम् अन्यानि उदाहरणानि अपि अत्र अस्माभिः द्रष्टव्यानि प्रजनयामकः यथा अभ्युत्सादयामकः इति निर्मितं खलु तद्वत् प्रजनयामकः इत्यपि भवति तत्र मूले च उक्तं प्राजिजनत् इत्यर्थः नाम लोके प्राजिजनत् वेदे तु प्रजनयामकः लोके इति न विकल्पेन इति तर्हि जनि प्रादुर्भावे इति भवति प्र इति उपसर्गः प्रजन् इति भवति तदेव आम् इति भवति प्रकृतसूत्रद्वारा ततश्च ण्यन्तः खलु धातुः अतः कृत्वा इकारस्य गुणः अयादेशः अत्र वृद्धिः न भवति मित्वात् प्रायः ह्रस्वः भवति इति चिन्तयामि अपि च तदेव अक् इति धातुः लुङ्परकः अत्र अनुप्रयुज्यते प्रजनयामकः इति रूपं सिद्धं भवति प्राजिजनत् अजीजनत् इति यथा पूर्वं जनधातोः पठनसमये प्रयोगः साधितः तद्वदेव भवति
नाम तत्र तदेव लुङ् तिपु अडागमः चिलिः चङादेशः धातोः द्वित्वम् अभ्यासकार्याणि कृत्वा निलोपः सन्वद्भावः इत्थं दीर्घादिकञ्च भवति प्रजीजनत् इति सिद्धं भवति। ततः अग्रे पश्यामः। चिकयामकः मूले अस्ति खलु चिकयामकः अचैषीदित्यर्थे चित्नोतेरां द्विवचनं कुत्वञ्च इत्युक्तम्। तदेव अत्र चियचयने आम् प्रत्ययः सूत्रेण निपात्यते द्वित्वं चिचि आम् कुत्वं चिकि आम् इकारस्य गुणः नाम इकारः नाम णिचालब्धः यः इकारः तस्य एकारः अयादेशः अकः इत्येतस्य अनुप्रयोगः चिकयामकः। अचैषीत् इति लोके भवति। अचैषीदित्यर्थे पश्यन्तु मूले पुस्तकं पश्यन्तु। अचैषीदित्यर्थे चिनोतेः आम् द्विर्वचनं कुत्वञ्च नाम एतत् सर्वमत्र निपातितं वर्तते इति भावः। अग्रे सूत्रे मूले पश्यन्तु सूत्रे रमयामकः इत्यस्ति खलु। तत्र रमयामकः अरीरमत् इति रूपद्वयं प्रदत्तं वर्तते। रमुक्रीडायां रम् इति धातुः भवति ण्यन्तः चेत् रमि इति भवति। अमन्तत्वात् अत्र उपधः वृद्धिः न जायते। जनधातुः अपि जनि जृष जृम क्वसुरन्तो मन्ताश्च इत्यादि गणसूत्रमस्ति खलु तेनैव तत्र अस्य मित्वं ह्रस्वत्वं च अवगन्तव्यम्। एवं तर्हि रमयामकः तदेव आम् प्रत्ययः अकः इत्येतस्य च अनुप्रयोगः। तदिदं सर्वं पूर्ववत् अत्रापि अस्माभिः द्रष्टव्यं भवति। ततः अग्रे किमुच्यते पश्यामः। पावयां क्रियात् रमयामकः इति तदनन्तरं सूत्रे अस्ति खलु पावयां क्रियात् विदामक्रम् एतद्रूपद्वयम् इतोपि चर्चनीयम् अस्ति। पावयां क्रियात् पाव्यात् इति लोके इति मूले दृश्यते खलु। तर्हि प्रकृते पवतेः पुनातेर्वा ण्यन्तात् आशीर्लिङ्ग्याम् आशीर्लिङ्गि आम् आम् प्रत्ययः भवति। क्रियात् इति अनुप्रयोगश्च निपात्यते इति शेषः। सम्यक् पावयां क्रियात् कथयति क्रियादिति करोतेर् आशीर्लिङ्गि रूपमिदं भवति इति शेषः। ततः पाव्यादिति लोके व्याख्याततः पूर्वं किं कथयति लिङाशिषि इत्यार्धधातुकत्वाद् विकरणाभावः रिङ्क्षयग्लिङ्षु इति अस्ति खलु। रिङादेशः भवति नाम क्रियात् इत्येतस्य रूपसिद्धिं स्मारयन् अस्ति तावदेव नूतनः विषयः नास्ति यः कोऽपि इति रिङ्। अतः पावयां क्रियात् इति प्रयोगे एतदेतत् अत्र निपात्यते। पाव्यात् इति तु अस्माकं स्पष्टमेव अस्ति। ततः विदामक्रम् अन्तिमः यः शब्दः निपातितः अस्ति तत्र कथयति विदेर्लुङि आम् नाम आम् इति प्रत्ययः भवति। गुणाभावः लुङन्तकरोत्यनुप्रयोगश्च अक्रन् इति लुङन्तस्य अनुप्रयोगः वर्तते। तत्र चिलेः लुक् भवति लेर्लुक् भवति मन्त्रेकसफुरण इत्यादिना। ततः लोके तु अवेदिषुः इति भवति। स च विषयः स्पष्टः अस्ति एव इति एतावान् विषयः एतेषु प्रयोगेषु भवति। वैदिकाः इमे प्रयोगास्तत्र भवन्ति। सम्यक् ततः अग्रिमं सूत्रम् अधुना अस्माभिः पठनीयं वर्तते। अग्रे सूत्रं वर्तते व्याख्याता इङ्गितं करोति गुपेः इति।
तत्र मूले पश्यामश्चेत् गुपेश्छन्दसि तद् तृतीयाध्यायस्य प्रथमपादस्य 50 इदं सूत्रं तत्र भवति। तत्र प्रकृते च्लेः सिचित्यतः च्लेः इत्यनुवर्तते, अणिश्रीदुसृभ्यः कर्तृचङ् इत्यतः चङ् इत्यनुवर्तते, विभाषा धेट्स्योः इत्यतः विभाषा इति च अनुवर्तते। तत्र कथयति च्लेश्चङ् वा इति, च्लेः स्थाने चङ् भवति, विकल्पेन भवति इति सूत्रस्य अर्थः शेषपूरणेन उच्यते। गुपधातोः छन्दसि यः विहितः च्लीः तस्य स्थाने चङ् इति विकल्पेन भवति इत्यर्थः। व्याख्याता किं कथयति? आयप्रत्ययाभावस्थले एव इदं सूत्रे केवलस्य उच्चारणात् इति। सूत्रे केवलस्य धातोः उच्चारणात् इति चिन्तयामः। एवं खलु? तत्र गुपधातोः अपि च ण्यन्ताः धातवः अपि च श्री इत्यादयः ये भवन्ति खलु, तेभ्यः णिश्रीदुसृभ्यः कर्तृचङ् इत्यनेन अपि च इत्यनेन नित्यत्वं नित्यम् अपि च विभाषा धेट्स्योः इत्यनेन विकल्पेन चिलेः स्थाने चङ् भवति। अतः तेन अत्र विकल्पेन प्राप्तिः न भवति इति कृत्वा एषः विकल्पः आरब्धः वर्तते। अजूगुपतम् इति व्याख्याता कथयति। मूले प्रयोगं पश्यामश्चेत् अजूगुपतं युवम् इति प्रयोगः साध्यते। तत्र गुपूरक्षणे व्याख्याता रूपसिद्धिं कथयति। गुपूरक्षणे तस्थस्थमिपान्त इति थस्तं थसस्तं नाम थसस्थाने तमादेशः भवति। तुजादिनां दीर्घोऽभ्यासस्य इति अभ्यासस्य दीर्घः। सम्यक् एवं खलु? तदेव गुपधातोः लुङ् थस् प्रत्ययः तमादेशः गुप्तं च्लिप्रत्ययः तस्य स्थाने प्रकृतसूत्रेण विकल्पेन चङादेशः भवति। चङ् इत्यनेन धातोः द्वित्वं भवति। अभ्यासकार्यं हलादिशेषः कुहोश्चु इत्यनेन चुत्वं। ततः अनन्तरं मुख्यत्वेन कार्यम् उक्तं वर्तते ग्रन्थकारेण व्याख्यात्रा यत् तुजादीनां दीर्घोऽभ्यासस्य इत्यनेन दीर्घः भवति। अजूगुपतम् इति द्विवचने रूपमिदं सिद्धं भवति। गृहान् अजूगुपतं युवम् इति। ततः लोके तु अगौप्तम् इति कथयति। ऊदित्वात् इडभावे नाम इटः अभावपक्षे वदव्रज इति वृद्धिः। वदव्रजहलन्तस्य आच इत्यनेन वृद्धिः भवति। अगौप् स तम् एवं खलु? चिलि भवति, चिलेः स्थाने सिच् भवति। झलोझलि इति सिचः लोपः। इट् पक्षे अगोपिष्टम् इत्यपि यद्यपि मूलेनोक्तं परन्तु अस्माभिः स्वयं ज्ञेयम् इति भावः। आयप्रत्यये अगोपायिष्टम् इत्थं चत्वारि छन्दसि छन्दसि चत्वारि रूपाणि भवन्ति इति भावः। गुपु धूप विच्छि पणिपनिभ्य आयः इति पूर्वं पठितं खलु, तेन इति भावः। कथयति लोके तु चङं वर्जित्वा त्रीण्येविति विवेकः। लोके त्रीणि एव व्यवह्रियन्ते इति भावः। इति अयं कश्चन विशेषः एतत् सूत्रगतः भवति। अग्रिमं सूत्रम् अधुना पश्यामः। व्याख्याता इङ्गितं करोति नोनयतीति। मूले पश्यामश्चेत् सूत्रं भवति नोनयति ध्वनयत्येलयत्यर्दयतिभ्यः इति भवति। प्रकृतसूत्रे द्वे पदे भवतः
एकं पदं न इति प्रथमं भवति अव्ययभूतम्। अपि च ऊनयति ध्वनयत्येलयत्यर्दयतिभ्यः इति अपरं पदं भवति पञ्चमी विभक्तेः बहुवचनान्तम्। विग्रहः इत्थमत्र ज्ञेयः। ऊनयतिश्च ध्वनयतिश्च एलयतिश्च अर्दयतिश्च ऊनयति ध्वनयत्येलयत्यर्दयतयः तेभ्यः ऊनयति ध्वनयत्येलयत्यर्दयतिभ्यः। एवम् इतरेतरयोगद्वन्द्वः अत्र ज्ञेयः। प्रकृते तदेव गुपेश्छन्दसित्यतः छन्दसित्यनुवर्तते। पुनः च्लेः सिच्चित्यतः च्लेः अनिश्चितसृभ्यः कर्तृचङ् इत्यतः चङ् कर्तरि। अपि च आम् एते विषयाः अत्र अनुवर्तन्ते। धातोः इति अधिकारस्तु वर्तते एव। पश्यामः किं कथयति व्याख्याता, कथं सूत्रार्थं प्रति अस्मान् नयति। ऊनपरिहाणे ध्वनशब्दे इलप्रेरणे अर्धगतौ याचने च एभ्यः अण्यन्तेभ्यः च्लेः अणिश्री दुसृभ्यः कर्तृचङ् इति प्राप्तः च्ङादेशः न इत्यर्थः। एवं खलु। तदेव मूले च शेषपूरणेन सूत्रार्थः उक्तः वर्तते। च्लेश्चङ् न, च्लेः चङ् अत्र न भवति इति भावः। एवं किल। ततः व्याख्याताग्रे कथयति ध्वनयतिरपि चुरादिः अदन्तः घटादिर्नान्तश्च इति। अर्दयितिस्तु हेतुमण्यन्तः। एवं खलु। एवम् अत्र पठिताः धातवः ण्यन्ताः परिचायिताः। नाम एवम् अत्र मूलतः अयमयं धातुः भवति, तस्य ण्यन्तम् एवमेवम् अत्र रूपं गृहीतं वर्तते। एभ्यः च्लेः चङ् न भवति इति उक्तम्। ततः प्रयोगं साधयामः। किम् अग्रे लक्ष्यं वर्तते तत् पश्यामः। व्याख्याता कथयति ऊनयीरिति। ऊनयीरिति इति यद् उदाहरणं प्रदर्शितं ततः पूर्वं वस्तुतः पूर्णविरामः स्थापनीयः। मध्यमपुरुषैकवचनम् इति कथयति। वस्तुतः मूले कथं तत्र वेदवाक्यमेव दत्तमस्ति। किं मा त्वायतो जरितुः काममूनयीः इति। ऋग्वेदे प्रथममण्डलस्य 53 सूत्रस्य तृतीयस्य मन्त्रस्य अयमंशः। मा त्वायतो जरितुः काममनूयीः कामम् ऊनयीः। समीचीनम्। ऊनयीः इति प्रयोगः अत्र साधनीयः वर्तते। ऊनधातुः तस्मात् णिच् भवति। ऊनपरिहाणे इति उक्तं खलु व्याख्यात्र, सः भवति। ततः लुङ् भवति। व्याख्याता कथयति मध्यमपुरुषैकवचने मध्यमपुरुषैकवचनम् इदं भवति इति भावः। सम्यक्। ततः अग्रे च कथयति माङ्योगे न माङ्योगे इति आट् प्रतिषेधः। नाम अजादिः धातुः वर्तते चेदपि आट् प्रकृते न भवति इति। छन्दसि तत्र क्वचिन्न भवति। ततः ऊनि सि चिलिलुङ् इत्यनेन चिलि। ततः णिश्रितुसृभ्यः कर्तृचङ् इत्यनेन चङादेशः प्राप्तः। तस्य नोनयति ध्वनयत्येलयत्यर्दयतिभ्यः इत्यनेन सूत्रेण निषेधः उच्यते। ततः चिलेः सिजादेशः भवति। ईडागमः भवति। अस्ति शिवप्रकृते इत्यनेन सिचः ईडागमः भवति। इट ईट् इत्यनेन सकारस्य लोपः भवति। ऊनि ईस् इति भवति। पुनः
णिज् रूपस्य इकारस्य गुणः भवति, अयादेशः भवति, ऊनय ईस् ऊनयीस् सस्य ऋत्विसर्गे सति ऊनयीः इति रूपं सिद्धं भवति। व्याख्याता किं कथयति पश्यामः। इदमिन्द्रं प्रति सव्यस्य ऋषेर्वचनं, वेदे इदमस्ति। त्वायतः त्वामिच्छतः जरितुः स्तोतुः मम कामम् अभिलाषं मा ऊनयीः ऊनं मा कार्षीः इत्यर्थः। नाम उदाहरणस्य अर्थः उच्यमानः वर्तते। औननत् इति भाषायाम् अस्तु, मध्यमपुरुषः चेत् औननः इति भवेत् खलु भाषायाम्। ऊन इ ण्यन्तात् लुङ्, मध्यमपुरुष एकवचने सिप्, आडागमः आटश्च इत्यादि वृद्ध्यादिकं सर्वं भवति। णिश्रितुसृभ्यः कर्तृचङ् इत्यनेन चलेः चङादेशः भवति। धातोः द्वित्वं नाम तदेव अजादेर्द्वितीयस्य आ उ न इ इस् इ अस् तदा णेर्णिट् इति णेर्लोपः भवति। आटश्च वृद्धिः इति उक्ता एव। औननस् इति जायते सस्य ऋत्विसर्गे सति औननः इति प्रयोगः तत्र सिद्धः भवति। यद्यपि मूले अयं लौकिकः प्रयोगः न दत्तः अस्ति, व्याख्यात्रा उक्तम्, अतः किञ्चिदत्र उपस्थापितम्। ततः अग्रे किं कथयति इति चेत् व्याख्याता चुरादेः अधिध्वनत्, तत्र ध्वनधातोः रूपं तत्र मूले न दृश्यते। सः उदाहरणद्वयमेव उपस्थापितवान् अस्ति। ऊनयीः इति एकम्, अपि च मा त्वाग्निर्ध्वनयीत् अग्निर्ध्वनयीत् इति। तर्हि ध्वनशब्दे इत्यपि अस्ति खलु, तस्य उदाहरणं दत्तवान् अस्ति। तर्हि ध्वनयीत् इति तु सामान्य नाम भ्वादेः, चुरादेः तु अधिध्वनत्, तत्र द्वित्वादिकं सर्वं भवति इति कथयति। वस्तुतः ध्वनयीत् इति साधनीयं। ध्वनधातुः णिच् भवति, ध्वनि इति जायते, घटादिः अयं वर्तते चौरादिकः, एवं खलु। अतः प्रकृते तदेव नाम चिलिलुङि णिश्रितुसृभ्यः कर्तृचङ् इति चङादेशः प्राप्तः, तस्य नोनयत् इत्यादिना निषेधः क्रियते। चिलेः सिच् इति भवति। इडागमः अस्ति सिजोप्रत्यनेन इडागमः भवति। ईट् इत्यनेन सकारस्य लोपः, ध्वनि ईस्। माङ् अस्ति वाक्ये इति कृत्वा अडागमः न भवति, आयादेशादिकं कृत्वा ध्वनयीत् इति भवति। वस्तुतः ध्वनधातुः णिजन्तः एव खलु, भ्वादिस्तु नास्ति किल। नैव, भ्वादिरपि वर्तते ध्वनशब्दे, एवं खलु। तर्हि चुरादेः अदध्वनत् इति व्याख्याता कथयन्नस्ति। एवम् अन्यानि रूपाणि न दत्तानि सन्ति। यतः एलयति इति पठितं खलु सूत्रे, तस्य रूपं व्याख्यात्रा उच्यमानमस्ति। ऐलयीत्, अर्दयति इत्यस्य आर्दयीत्, आर्दिदत्, ऐलिलत् इति लोके, नाम आर्दिदत् इति अपि च ऐलिलत् इति लोके भवति, यत्र णिश्रितुसृभ्यः कर्तृचङ् इत्यस्य प्रवृत्तिः भवति। यत्र चङ् न भवति, नाम नोनयति इत्यस्य इति निषेधस्य यत्र प्रवृत्तिः भवति, तत्र तु तदेव ऐलयीत्, आर्दयीत्, आर्दिदत् इत्यादीनि एव रूपाणि भवन्ति इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना वयम् अग्रिमं सूत्रं पश्यामः। अग्रे
व्याख्यातासूत्रम् अग्रिमं सूत्रं प्रति इङ्गितं करोति। कृमृदृ मूले पश्यामश्चेत् कृमृदृरुहिभ्यश्छन्दसि इति भवति तत्र इदं सूत्रम्। ऊनषष्टितमं सूत्रमिदम् अष्टाध्याय्यां तृतीयाध्यायस्य प्रथमे पादे भवति। अस्तु, प्रकृते पदपरिचयः द्रष्टव्यः। कृमृदृरुहिभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं भवति। छन्दसि इति सप्तमी विभक्तेः एकवचनान्तं भवति। अत्र प्रथमस्य पदस्य विग्रहं पश्यामश्चेत् कृमृदृरुहि इतरेतरयोगद्वन्द्वः भवति एतेषां। कृमृदृरुहि एते चत्वारः धातवः। अतः इतरेतरयोगद्वन्द्वात् पञ्चमी विभक्तेः बहुवचनान्तम् इदं भवति। छन्दसि इति सप्तम्यन्तम् इति तु अस्ति एव। चिलेः सिचित्यतः चिलेः अस्ति वक्तिख्यातिभ्योम् इत्यतः अङ् इति अनुवर्तते। अपि च इदितो वा इत्यतः वा इति च अनुवर्तते। अतः एव शेषपूर्णेन सूत्रार्थः इत्थं मूले उक्तः। च्लेरङ् वा चिलेः अङ् वा भवति विकल्पेन भवति इति भावः। एवं खलु? नाम एभ्यः धातुभ्यः यः चिलि इति प्रत्ययः विधीयते तस्य स्थाने अङ् विकल्पेन भवति इति। तद् व्याख्याता अपि तथा कथयति। चिलिलुङ् इत्यतः चिलिरिति अस्यति वक्ति इत्यतः अङिति इरितो वा इत्यतः वेत्यनुवर्तताः चिलिरित्यादि। अस्तु, उदाहरणं पश्यामः। इदन्तेभ्यो करं नमः इति अस्ति उदाहरणम्। तर्हि प्रकृते साधनीयः प्रयोगः यः अस्ति सः अस्ति अकरं। व्याख्याता कथयति डुक्रीय करणे मिप् नाम डुक्रीयकरणे इति धातोः मिप् इति प्रत्ययः भवति। कृमि अङ्गीकृते ऋदृशोङि गुणः इति गुणः। एवं खलु? नाम मुख्यः विषयः एव एतेन प्रकृते उच्यमानः वर्तते। अन्या रूपसिद्धिः तु अस्माभिः स्वयं साधनीया। कृ लुङ् मिप् कृ मिप् ततः मिपः अमादेशः भवति खलु। अडागमः चिलिलुङि चिलिप्रत्ययः भवति। चिलेः सिच् सिचं प्रबाध्य कृमृदृरुभ्यश्छन्दसि इत्यनेन आदेशः भवति। अकृ अ अम् ऋदृशो गुणः इत्यनेन गुणः भवति। अकर् अ अम् अकरम् इति भवति। लोके तु अकार्षम् इति अस्माभिः पूर्वं साधितमेव अस्ति। ततः अमरत् कृमृ मृ इति द्वितीयः धातुः वर्तते खलु। मृङ् प्राणत्यागे इति भवति खलु धातुः, तस्य इदं रूपं भवति अमरत्। किं कथयति व्याख्याता? मृङ् प्राणत्यागे व्यत्ययेन परस्मैपदं। व्यत्ययो बहुलमित्यत्र व्यत्ययः अग्रे पठिष्यते अस्माभिः। तेन प्रकृते परस्मैपदं भवति भावः। अन्यथा म्रियते म्रियेते म्रियन्ते इति आत्मनेपदविधानं तत्र भवति खलु। अतः तर्हि तद् मृ लुङ् तिप् मृ तिप् अडागमः अमृति चिलिलुङि चिलिप्रत्ययः चिलेः सिच् प्राप्तः परन्तु प्रकृतसूत्रेण अङादेशः अमृ अत् ऋदृशो गुणः इत्यनेन गुणः अमृ अत अमरत् इति रूपं भवति अत्र सिद्धम्। किं कथयति व्याख्याता? अदरत् इति। अदरत् इति प्रयोगः मूले तु न दृश्यते। दृङ् विदारण इति धातोः किमपि नास्ति, पूर्वदेव प्रक्रिया वर्तते। दृ लुङ् दृ तिप् अट् अदृ तिप् चिलिचिलेः सिच् प्राप्तिः परन्तु एतेन अङादेशः अदृ अत ऋदृशो गुणः इत्यनेन ऋवर्णस्य अर् इति गुणः द अर् अत अदरत्।
इतश्च इति इकारलोपः अपि द्रष्टव्यः अदरत् इति रूपं सिद्धं भवति। रुहि इति अस्ति खलु अन्त्यः धातुः रुहबीजजन्मनि तत्र व्याख्याता किमुक्तम् अदरत् ध्रुवविदारणे अस्तु अरुहद् इति मूले पश्यन्तु यत् सानोः सानुमारुहत् वस्तुतः आरुहत् इति अस्ति तत्र आङ् उपसर्गपूर्वकात् लुङ् अरुहत् इति उच्यते चेत् सवर्णदीर्घे सति आरुहत् इति जायते। व्याख्याता कथयति रुहबीजजन्मनि प्रादुर्भावे च सम्यक् तदेव तिप् भवति अडागमः भवति चिलिलुङि चिलि प्रत्ययः चिलेः स्थाने सिच् भवति अरुह त अरुहत् इति जायते। सम्यक् आङ् यः उपसर्गः तेन सवर्णदीर्घश्चेत् आरुहत् इति भवति। लोके तु अकार्षीत् इति भवति तच्च अस्माभिः पूर्वं साधितमेव वर्तते। अन्येषामपि लौकिकानि उदाहरणानि कथयति अमृत अदारीत् अरुक्षत् इत्यादीन्यपि अन्यानि रूपाणि लोके भवन्ति इति भावः। इति चिलेः विकल्पेन अङ्विधायकमिदं सूत्रम् उक्तवान् ग्रन्थकारः अत्र। इदानीं वयम् अष्टाध्याय्यां बहूनि सूत्राणि पठितवन्तः स्मः। अतः अष्टाध्याय्याम् इतः अग्रे नाम कृमृदृरुहिभ्यश्छन्दसि इतः बहु अग्रे गत्वा त्रयोविंशत्यधिकशततमं सूत्रं तत्र भवति तदिदम् अधुना पठनीयं वर्तते। व्याख्याता इङ्गितं करोति छन्दसि मूले पश्यामश्चेत् तत्र समग्रं सूत्रम् इत्थं भवति छन्दसि निष्टर्क्यदेवहूय प्रणियो पुनः पठामि क्षन्तव्यः छन्दसि निष्टर्क्यदेवहूय प्रणियोन्नियोच्छिष्यमर्यस्तर्याधुर्यखन्यखान्यदेवयज्ञा पृच्छप्रतिशीव्यब्रह्म वाद्यभाव्यस्ताव्योपचायप्रडानि इमानि इदम् अत्र सूत्रं भवति। सूत्रस्य पदच्छेदं पश्यामः। छन्दसि छन्दस् इति सकारान्तस्य सप्तमी विभक्तेः एकवचनान्तमिदं भवति। ततः निष्टर्क्यदेवहूय प्रणियोन्नियोच्छिष्यमर्यस्तर्याधुर्यखन्यखान्यदेवयज्ञा पृच्छप्रतिशीव्यब्रह्मवाद्यभाव्यस्तायोपचायप्रडानि इति प्रथमाविभक्तेः द्विवचनान्तं भवति। इतरेतरयोगद्वन्द्वः प्रकृते भवति। केषां शब्दानाम् इतरेतरयोगद्वन्द्वः भवति चेत् निष्टर्क्य देवहूय प्रणीय उन्नीय उच्छिष्य मर्य स्तर्या ध्वर्य खन्य खान्य देवयज्ञा आपृच्छ्य प्रतिशीव्य ब्रह्मवाद्य भाव्य स्ताव्य उपचाय्य पृड इति 17 प्रायः एते अत्र वर्तन्ते। एते निपात्यन्ते। तर्हि 17 शब्देषु एषु किं निपात्यते इति वयं सकृत् पश्यामः तावत्। तत्र ग्रन्थकारः क्रमशः वदन्नेव अस्ति यत् किं किं प्रकृते निपात्यते इति भावः। आरम्भे शब्दः भवति तत्र निष्टर्क्य इति। व्याख्याता कथयति निष्टर्क्यादयः शब्दाश्छन्दसि निपात्यन्ते इति सूत्रार्थः। अस्तु सूत्रार्थः तु ज्ञातः। तर्हि प्रथमः यः शब्दः निष्टर्क्य इति वर्तते तत्र किं किं निपातितं वर्तते इत्येतं विषयमादाय चर्चां कुर्मः।
आम् व्याख्याता इङ्गितं करोति क्यपि प्राप्ते इति ऋतुपदाच्च इति सूत्रेण अस्तु तत्पश्चात् पूर्वं किमुक्तं कृन्ततेः निस्पूर्वात् क्यपि प्राप्तेण्यत् एवम् एवं नाम तत्र निस् इति उपसर्गपूर्वकात् कृन्ततेः अर्थात् कृतिच्छेदने इति धातुः भवति अस्मात् धातोः तत्र ऋतुपदाच्च ऋतुपदत्वात् ऋतुपदाच्च इत्यनेन सूत्रेण क्यप् प्राप्तः परन्तु ण्यत् प्रकृते निपात्यते सम्यक् क्यप् नापेक्षितः अतः ण्यत् निपात्यते सम्यक् कृन्ततेः निस्पूर्वात् क्यपि प्राप्ते ण्यत् निपात्यते आद्यन्तयोर्विपर्यासः निसश्यत्वञ्च इति कथयति नाम कृत् धातुः वर्तते खलु अपि च किं पूर्वः निस्पूर्वः निस् कृत् य इति स्थितिः जाता खलु इदानीं प्रकृते आद्यन्तयोः नाम धातौ यः आद्यन्तः वर्णः वर्तते आदिवर्णः कः वर्तते ककारः अन्त्यः वर्णः कः वर्तते तकारः मध्ये कः अस्ति स्वरः ऋवर्णः अतः आद्यन्तयोः विपर्यासः भवति नाम ककारस्थाने तकारः आगच्छति तकारस्थाने ककारः आगच्छति तर्हि किं जातं निस् तृक निस् तृक य गुणः भवति य अर्थात् ण्यत् अस्ति गुणः भवति अतः निस् निस् त अर्क निस्तर्क य निस्तर्क्य इति जातं ततः षत्वञ्च नाम षत्वमपि अत्र निपात्यते सम्यक् निष्टर्क या निष्टर्क्य यदि तु क्यप् स्यात् तर्हि तु गुणः न स्यात् पुगन्तलघुपदस्य च लघुपदत्वं वर्तते खलु नैव लघुपदत्वं नास्ति खलु एतद् लघुपदत्वमेव अस्ति कृतिछेदने इति अस्ति खलु सत्यं सत्यम् अतः प्रकृते आम् लघुपदगुणे सति नाम क्यप् यदि स्यात् तर्हि तु कित्वात् ङिति च इत्यस्य प्रवृत्त्या लघुपदगुणः न स्यात् अतः ण्यदन्तः अयं निपात्यते इति भावः अतः तत्र उदाहरणं दीयते निष्टर्क्यं चिन्वीतपशुकामः इत्यस्ति पशुकामः निष्टर्क्यस्य चयनं कुर्यात् इति निष्टर्क्यं चिन्वीतपशुकामः प्रदक्षिणं पर्यस्योर्ध्वग्रन्थिं निष्टर्क्यं बध्नाति ऐतिरीय आरण्यकग्रन्थे इदं वचनं भवति काशिकां पश्यामः चेत् तत्र अन्यानि अपि उदाहरणानि प्राप्यन्ते अन्यत्रापि वदति गर्भाणां धृत्यै निष्टर्क्यं बध्नाति प्रजानां तैत्तिरीयसंहितायाम् इदं भवति ततः गर्भाणां धृत्या अप्रपादाय निष्टर्क्य बध्नाति काण्वसंहितायां भवति एवं रीत्या तत्र काशिकायाम् इतोपि उदाहरणानि अस्माभिः द्रष्टुं शक्यन्ते तर्हि एवम् एषः विशिष्टः प्रयोगः अत्र णिदन्तः निपातितः अग्रे देवहूय निष्टर्क्य देवहूय इति द्वितीयशब्दः वर्तते आहत्य 17 शब्दाः सन्ति इत्युक्तं खलु तत्र द्वितीयशब्दः भवति सूत्रे देवहूय इति तत्र कथयति देवशब्दे उपपदे ह्वयतेः जुहोतेर्वा क्यप् दीर्घश्च ह्वयतेः अर्थात् हुञ् इति धातोः अथवा जुहोतेः नाम हुदानादनयोः इति धातोः वा क्यप् प्रत्ययः अपि च दीर्घश्च धातोः निपात्यते इति भावः तर्हि प्रकृते देव हु धातुमिति स्वीकुर्मः देव हु क्यप् देव हु या क्यपः या अवशिष्यते दीर्घत्वमपि निपात्यते देव हूय
सिद्धं भवति। ह्वय धातोः अपि सिद्ध्यति खलु इत्युक्तं खलु, मूले एव उक्तं खलु, नाम ह्वयतेः जुहोतेर्वा नाम ह्वय इति धातोः अपि भवति। अतः तत्र हूयतेः अयं प्रयोगः अत्र निपातितः। ह्वय धातोः अपि अयं प्रयोगः निपातितः भवति। तत्र कथमिति चेत् आम्, तत्र सम्प्रसारणं पूर्वरूपादिकं सर्वं दीर्घत्वमपि द्रष्टव्यम्, अपि च देवहूय इति शब्दः अत्र सिद्धः भवति। अस्य प्रयोगः यः प्रदर्शितः वर्तते तत्र ग्रन्थे, तत्र पश्यन्तु, स्पर्धन्ते वा उ देवहूये प्र उत आभ्यां, नैव प्र उत इत्यतः तु भिन्नः विषयः आरब्धः, परन्तु इदम् उदाहरणं प्रकृते प्रदर्शितं वर्तते। किं स्पर्धन्ते वा उ देवहूये, तर्हि देवहूय इति शब्दः सिद्धः खलु। देवहूय इति शब्दस्य सप्तमी विभक्तेः एकवचने अयं शब्दः देवहूये इति वेदे यत् उदाहरणं प्रयुक्तं तदत्र ग्रन्थकारेण निर्दिष्टं वर्तते। समीचीनम्। अधुना अत्र अग्रिमम् उदाहरणं पश्यामः। तद् भवति प्रणीयः इति। छन्दसि निष्टर्क्य देवहूय प्रणीय इति भवति। प्रणीय इत्यत्र किं किं निपात्यते इति कथयति ग्रन्थकारः। प्र उत आभ्यां नयतेः क्यपु, क्यप प्रत्ययः निपात्यते। तर्हि पश्यन्तु, अत्र क्यप अस्ति इति कृत्वा तस्य कित्वात् गुणः न भवति, अन्यथा प्रणयः उन्नयः इति च स्यात्, परन्तु प्रणीयः उन्नीयः इति भवति। उदाहरणद्वयस्य विषये अत्र इदम् उच्यमानं वर्तते। एवं खलु। अतः प्रपूर्वकात् नी धातोः अत्र अणत्वं भवति, उन्नीयः इत्यत्र तु निमित्तं नास्ति इति कृत्वा अणत्वमपि न भवति। प्रणीयः उन्नीयः इति सिद्ध्यति। ततः परम् अग्रिमं शब्दं यदि पश्यामः, प्रणीयोन्नीयोच्छिष्य उच्छिष्य इति वर्तते। तस्यापि व्याख्यात्रा चर्चा न कृता वर्तते, परन्तु वयं पश्यामः, मूलं पश्यामश्चेत् उत्पूर्वाच्छिषेः क्यपु इति। नाम उत् इति पूर्वकात् यः शिस् इति वर्तते धातुः, तस्मात् अत्र क्यप् अस्माभिः अवगन्तव्यः। शिश्लु विशेषणे इति भवति खलु धातुः, तस्य विषये अत्र उच्यमानं वर्तते। उत् शिष क्यप् उत् उत् सन्धिकार्यं यदा कुर्मः षष्ठ्योटि इत्यादिकं, ततः प्रकृते छत्वममैति वाच्यम् इति वक्तव्यं प्रायः। उच्छिष्य यथा तद्शिवः तच्छिवः इत्यादि सन्धिकार्याणि भवन्ति खलु, तद्वत् प्रकृतेपि अतः उच्छिष्यः इति अपि प्रयोगः तत्र भवति। उच्छिष्य तदनन्तरं मर्यः इति प्रयोगः दृश्यते सूत्रे। कथयति ग्रन्थकारः, मूलमेव द्रष्टुं शक्नुमः। मृङः मृङ् स्त्रियध्रिभ्यः यत्, अयं युगपदपि तत्र मर्य स्तर्या ध्वर्य एतेषां त्रयाणाम् अपि विषये युगपत् कथयन् अस्ति। नाम अत्र यत् प्रत्ययः क्रमशः निपात्यते इति भावः। मर्यः इत्यत्र मृङ् प्राणत्यागे इति धातुः भवति, प्रकृतसूत्रेण यत् इति प्रत्ययः निपात्यते, गुणः धातोः भवति मर्या इति सिद्धं भवति। समीचीनं। पुनः स्तृञ इति धातोः अपि आच्छादनार्थकः यः भवति धातुः स्त्रियं, तस्मादपि अत्र यति सति स्तर्या इति स्त्रियामेव अयम् इति कथयति। नाम स्तर्या इति प्रयोगः स्त्रियामेव भवति। अतः एव तत्र सूत्रे अपि विशेषेण मर्यस्तर्या, स्तर्या इति नोक्तं, स्तर्या नित्यस्त्रीत्वध्वननाय स्तर्या इत्युक्तं। सम्यक्। ततः ध्वर्यः इत्यस्ति। ध्रु इति धातुः, तस्मात्
यति सति ध्वर्यः इति प्रयोगः सिद्धः भवति। अन्येषु च शब्देषु अत्र किं किं निपातितमस्ति तद् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुणैर्महर्षिभिरहृदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च अस्माकं क्रमे वैदिकीप्रक्रिया इत्येतस्य प्रकरणस्य तृतीयस्य अध्यायस्य प्रथम एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।